శ్రీ గురుభ్యో నమః. శ్రీ మాత్రే నమః. నవరాత్రుల్లో 3వ రోజు మనం పూజించే దేవి చంద్రఘంటాదేవి. ఆ దేవి మనకి విజయాన్ని మరియు గౌరవాన్ని ప్రసాదిస్తుంది. ఈ చంద్రఘంట మంత్రాన్ని జపించడం వల్ల ప్రతికూల శక్తులన్నీ కూడా మన నుంచి దూరం అయిపోతాయి. ఇక 3వ రోజు ఆరాధించవలసిన చంద్రఘంటాదేవి మంత్రాన్ని మనం కూడా జపించి ఆ దేవి అనుగ్రహాన్ని పొందుదాం. పిండజ ప్రవరారూఢా చంద్రకోపాస్త్రకైర్యుతా ప్రసాదం తనుతే మహ్యం చంద్రఘంష్టేతి విశ్రుతా. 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 పిండజ ప్రవరారూఢా చంద్రకోపాస్త్రకైర్యుతా
प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता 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 प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता
प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता
प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता
प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विश्रुता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता
प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता
प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता पिण्डजप्रवरारूढा चन्द्रकोपास्त्रकैर्युता प्रसादं तनुते मह्यं चन्द्रघंष्टेति विसृता। ॐ शान्तिः शान्तिः शान्तिः।